शिवः शक्त्या युक्तो यदि भवति सक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमप् अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयांसं पांसुं तव चरणपङ्केरुह भवं विरिञ्च सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनं सौरः कथमपि सहस्रेण शिरसां हरसंक्षुदेनं भजति भसितोद्दूलनविधिम्। अविद्यानमन्तस्तिमिरमिहरद्विपनगरी जडानां चैतन्यस्तबकं करन्दश्रुतिधरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभित्यभिनय भयात् त्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणो हरिस्त्वमाराध्य प्रणतजन सौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनेन लेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पं मोर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनर्थ तथाप्येकः सर्वं हेमगरिसते कामपि कूपाम् अपाङ्गात् ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदामा करकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पासं सृणिमपि दधाना करतलयः पुरस्तादास्तां नः पुरं थितुराहो पुरुषिका सुधासिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवनवती चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयं भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम् महीं मूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधरसारश्चरणयुगलान्तर्विगलितये प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमः सः अवाप्य स्वां भूमिं भुजगनभमध्यष्टवलयं स्वमात्मानं कृत्वा स्वपिशीकुलकुण्डे कुहरिणि चतुर्भ्यः श्रीकण्ठयः शिवयुवतिभ्यः पञ्चभिरपि प्रभिन्नाभ्यः शम्भोर्नवभिरपि मूलप्रकृतिभ्यः चतुश्चत्वारिंशद्वसुदलकलाश्रित्रिवलय त्रिरेखाभ्यः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगरकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतय यदा लोकोत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिससायुज्यपदवीम् नरं वश्यांसं नयनविरसं नर्मसु जडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणिबन्धाः कुचकलसविस्रस्तसिचया हठात् त्रुट्यत्काञ्च्यो विगलितदकुला युवतयः क्षितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषत्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् सरज्योत्स्ना शुद्धां ससीतजटाजुटमकुटां वरत्रासत्राणस्फटिकघटिकापुस्तककराम् सकृन्नत्वा नत्वा कथमिव सतां संनिदधते मधुक्षीरद्राक्षां कवीन्द्राणां चेतकमलवनबालतपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्यास्तरुणतरसरुङ्गारलहरी गभीराभिर्वाग्भिर्विदत् सवित्रीभिर्वाचां ससिमणिशिलाभङ्गरुचिभिर्वसिन्याद्याभिस्त्वां सह जननी सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभ्यः वचोभिर्वाग्देविवदनकमलामोदमधुरे तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्विमरुणिमणि मग्नां स्मरति यः भवन्त्यस्य त्रस्यद्वनहरिणशालिननयना सहोर्वस्या वस्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचेगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषी ते मन्मथकलाम् स सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकी किरन्तिमङ्गेभ्यः किरणनिकुरम्बामृतरसं हृदि त्वामाधत्ते हेमकरशिलामूर्तिमिव यः
स सर्पाणं दर्पं समेति शकुन्ताधिपा इव तटिल्लेखा तन्वीं तपंस सवेस्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलाम् महापद्माटव्यां मोदितमलमायेन मनसा महान्तः भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा मिति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्दब्रह्मेन्द्रस्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं सम्भोरपरमपि सङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनेनं कुचाभ्यामानमरं कुटलससचूडालमकुटम् जगत्सुते धाता हरिरवती रुद्रः क्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरिसस्तिरयति सदा पूर्वः सर्वं तदिदमनुगुणाति च शिव स्तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणपीठस्य निकटे स्थिता हेते सस्वन्मुकुलितकरोत्तम समकुटा विरिञ्च्यः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्राविरचना गत्यः प्रादक्षिण्यक्रमणं सनाद्याहुतिविधि प्रणामसंवेशसुखं खिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिसतमखाद्या दिविशदः करालं यत्क्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननी ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभभिदः कठोरे कोटिरे स्खलसि जहि जम्भारमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयतस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्घरुणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिणयन समृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति निराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रै पशुपत्यः पुनस्त्वनिर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातितरदिदम् शिवः सिक्त्यः कामः क्षितिरथ रव्यः शीतकिरणः स्मरो हंसः सक्रस्तदनु च परामारहरयः अमी हृल्लेखाभिस्तिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननी नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितेमिदमादौ तव मनो निधायके नित्ये निरवधमहाभोगरसिका भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलया शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिसतये शरीरं त्वं सम्भोः ससिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवती नवात्मानमनघम् अतशेषशेषित्यमुभयसाधारन्त्या स्थितः सम्बन्धो वां समरसपरानन्दपरयो मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषाच्चिदानन्दाकारं शिवयुवती भावेन बिभृशे तवाज्ञाचक्रस्थं तपंससिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविससशुचिनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्या हससिकिरणसारूप्यसरणे विधुतान्तर्ध्वान्ता विलसति चकोरिव जगति समुन्मीलत् संवित् कमल्मकरन्देकरसिकं भजे हंसद्वन्द्वं किमपि महतां मानसचरम् यदालपादष्टादशगुणितविद्यापरिणति यदा दत्ते दोषाद्गुणमखिलमभ्यः पयैव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननी महतीं तां च समयम् यदालोके लोकान् दहति महति क्रोधकलिते दयाद्रा या दृष्ट्यः शिशिरमुपचारं रचयति तटित्वन्तं सत्या तिमिरपरिपन्थिफिरणया स्फुरन्नानारत्नाभरणपरिणद्धयेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपुरेकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सह समया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदे विधिमुद्दिश्य दयया
సనాథాభ్యాం జగ్నే జనకజ్ననీమజ్జగదిదం